ನಮಸ್ಕಾರ ಸ್ನೇಹಿತರೆ ವಿದ್ಯಾ ಅಲ್ಲಿನ್ ಒನ್ ಚಾನಲ್ಗೆ ನಿಮಗೆ ಸ್ವಾಗತ ನನ್ನ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಂಡು ವಿಡಿಯೋ ನೋಡೋದ್ರ ಮೂಲಕ ನನಗೆ ಸಪೋರ್ಟ್ ಮಾಡಿ ಈ ವಿಡಿಯೋ ಇಷ್ಟ ಆದರೆ ದಯವಿಟ್ಟು ಒಂದು ಲೈಕ್ ಮಾಡಿ ಹಾಗೆ ಕಾಮೆಂಟ್ ಮಾಡಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹ ಕರುಣಾರಸ ಸ್ತೋತ್ರಂ ಚಕ್ರಪಾಣೆ भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीशशाश्वतशरण्यभवाब्धिपोता लक्ष्मीन्द्रसिंहमम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्तलक्ष्मीलसत्कुचसरोरुहराषहंस मम देहि करावलम्बं संसारदावदहनाकुलभीकरोरु ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मीन्द्रसिंह मम देहि करावलम्बं संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मीन्द्रसिंहमम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःख शतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मीन्द्रसिंहमम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिगात सकलार्तिनाश प्राणप्रयाणभवभीति समाकुलस्य लक्ष्मीन्द्रसिंहममदेहि करावलम्बम् संसारसर्पविशदिग्धमहोग्रतीव्रदंष्ट्राग्रहकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्दिनिवासशौरे लक्ष्मीन्दृसिंहममदेहि करावलम्बम् संसारवृक्षमघबीजमनन्तकर्मशाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्वय दुःख कफलिनं पततो दयालो लक्ष्मी मम देहि करावलम्बम् संसारसागरविशाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनि मम देहि करावलम्बम् संसारसागरनिमज्जनं दीनं विलोकय विभो करुणानिधेमां प्रह्लादखेदपरिहारकृतावतार लक्ष्मीन्दृसिंहमदेहि करावलम्बम् संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरादितस्य आर्तस्य मत्सरनिधाघसुखदुःखितस्य लक्ष्मीन्द्रसिंहममदेहि करावलम्बम् बद्ध्वागले यमभटा बहु तर्जयन्तः कश्यन्ति यत्र भवपाशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मीन्द्रसिंहमम देहि करावलम्बम् लक्ष्मीपते कमलनाभसुरेशविष्णो यज्ञेशयज्ञमधुसूदनविश्वरूप ब्रह्मण्यकेशवजनार्दन वासुदेव लक्ष्मीनृसिंहमम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्यतिष्ठन् वामेतरेण वरदाभयपद्मचिह्नम् लक्ष्मीन्द्रसिंहममदेहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरीन्द्रियनामदेयै मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीन्द्रसिंहमम देहि करावलम्बम् प्रह्लादनारदपराशरपुण्डरीकव्यासाधिभागवत पुङ्गवहृन्निवास भक्तानुरक्तपरिपालनपारिजात लक्ष्मीन्द्रसिंह मम देहि करावलम्बं लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् लक्ष्मीन्द्रसिंहचरणाब्जमधुर्वतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ता ते यान्ति तत्पदसरोजमखण्डरूपम् ते यान्ति तत्पदसरोजमखण्डरूपम् इति श्रीशङ्करभगवत्पूज्यपादविरचितं श्रीलक्ष्मीनरसिंहकरुणारसस्तोत्रं सम्पूर्णम्